ओम मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तद्धितप्रकरणे भवामः। तद्धितप्रकरणे अपि तत्र अपत्याधिकारप्रकरणम् अस्माकं प्रचलति। तस्य अपत्याधिकारप्रकरणस्य तत्र सप्तमः पाठः नैव अष्टमः पाठः गतपाठः अस्माकं प्रवृत्तः। तस्मिन् पाठे अस्माभिः तत्र तस्यापत्यम् इति सूत्रस्थम् एकं वार्तिकमादाय विमर्शः कृतः। तस्येदमित्यपत्येऽपि बाधनार्थं कृतं भवेत्। उत्सर्गः शेष एवासौ वृद्धान्यस्य प्रयोजनम् इति किञ्चन वार्तिकम्। तत्र अस्माभिः ज्ञातं यत् तस्यापत्यम् इत्यस्य सूत्रस्य अपेक्षा अस्त्येव। वृद्धसंज्ञकाः सन्ति ये शब्दाः, तेभ्यः अपत्यार्थे यः छप्रत्ययः प्राप्तः भवति तस्येदम् इत्यस्य अपवादभूतः, तस्य छप्रत्ययस्यापि बाधः तत्र भवतु, छप्रत्ययः तत्र न विहितः भवतु। तदर्थं तत्र तस्यापत्यम् इति पृथक् सूत्रं कर्तव्यमेव इति तत्र अस्माभिः दृष्टं। तस्यापत्यम् इत्यनेन अणविधीयते इति अस्माभिः तत्र ज्ञातमेव। अतः छप्रत्ययस्य बाधः तस्यापत्यम् इत्यनेन विधीयमानेन अणप्रत्ययेन क्रियते इति। तत्रैव अस्माभिः नाम मूले यदुक्तं योगविभागस्तु भानोरपत्यं भानवः इति, नाम तस्यापत्यमत इय इति सूत्रद्वयम् अकृत्वा योगविभागपूर्वकं तत्र सूत्रं यत् पठितं तत् सूत्रं पृथक्तया यत् कृतं तस्यापत्यम् इति तस्य प्रयोजनम् अस्त्येव इति तत्र तच्च प्रयोजनं स्फुटमेव, नाम छप्रत्ययस्य बाधः यथा स्यात् इति। तस्येदम् इत्यस्य अपवादः छप्रत्ययः, छप्रत्ययस्य बाधः यथा स्यात् तदर्थं पृथक् सूत्रं कर्तव्यमेव इति, एवं खलु। अतः एषः विषयः तत्र पठितः। तदनन्तरं समर्थानां प्रथमाद्वा इति सूत्रस्थः कश्चन विचारः तत्र पुनरपि अत्र आगत्य क्रियमाणः वर्तते। यद्यपि समर्थानां प्रथमाद्वा इति सूत्रं पूर्वम् अस्माभिः व्याख्यातं वर्तते, परन्तु तत्र विद्यमानानां पदानां प्रयोजनम् इत्यादि सर्वम् अधुना अत्र आगत्य चिन्त्यमानं वर्तते। अतः तत्र समर्थानाम् इति कुतः पठितं, नाम तस्य अर्थः अस्माभिः दृष्टः आसीत् परिनिष्ठितत्वं। तच्च कुतः पठितम् इति चेत् नाम तस्य अर्थः कः, नाम कृतसन्धेः कृतसन्धिकार्यं परिनिष्ठितत्वं नाम कृतसन्धिकार्यत्वं। तत् कुतः, तद् एतदर्थं यद् सौत्थितिः इत्यत्र सन्धेः पूर्वमेव तत्र तद्धितप्रत्ययत्वात् आदिवृद्धिः न स्यात्, अन्यथा सावुत्थितिः इति अनिष्टः प्रयोगः स्यात्। प्रयोगस्तु सौत्थितिः इति अपेक्षितः। तत्र एतद् ग्रन्थकारेण अकृतव्यूहपरिभाषायाः अपि किञ्चित् आलम्बनं स्वीकृतं। तत्र आक्षेपः आसीत् यद् अन्तरङ्गत्वात् तत्र सवर्णदीर्घः आदिवृद्धेः अपेक्षया आदौ एव प्रवर्तते, आदिवृद्धिश्च तद्धितप्रत्ययाधीना। अतः अन्तरङ्गत्वात् तत्र आदौ सवर्णदीर्घाख्यः सन्धिकार्यः प्रवर्तते खलु। अतः कापेक्षा
कृतसन्धिकार्यम् इति वचनस्य तत्र इति चेत् तत्रोक्तं तत्र अकृतव्यूहपरिभाषया तत्र अन्तरङ्गमपि सन्धिकार्यं सवर्णदीर्घाख्यं पूर्वं न प्रवर्तते। अतः तत्र अन्तरङ्गपरिभाषा नाम अकृतव्यूहपरिभाषाद्वारा अन्तरङ्गपरिभाषायाः बाधः भवति, अन्तरङ्गपरिभाषायाः अत्र प्रवृत्तिरेव न भवति इति कृत्वा प्रकृते कृतसन्धिकार्यम् इति अपेक्षितमेव। नाम अन्तरङ्गपरिभाषायाः अपवादपरिभाषा अकृतव्यूहपरिभाषा, अकृतव्यूहपरिभाषायाः अपि बाधनार्थं तत्र कृतसन्धिकार्यम् इति वचनं कर्तव्यं, नाम सामर्थ्यवचनम् अत्र कथनीयम् इति दीक्षिताभिप्रायः अस्माभिः तत्र ज्ञातः। यद्यपि अकृतव्यूहपरिभाषायाः तु अस्तित्वमेव नास्ति इति अस्माभिः प्राक्तनप्रकरणेषु अपि यथा पठितं तद्वद् अत्रापि स्मृतं। प्रकारान्तरेण भाष्यप्रामाण्यम् आदाय च प्रकृते नाम सन्धिकार्यमादौ भवत्येव इति तत् अस्माभिः प्रतिपादितं। विप्रतिषेधे परं कार्यमिति सूत्रभाष्ये परात् अन्तरङ्गं बलीयः इत्युक्त्वा सौत्थितिः इत्यत्र परामपि आदिवृद्धिं बाधित्वा अन्तरङ्गः एकादेशः इति सिद्धान्तः तत्र प्रतिपादितः इति भाष्यानुसारम् अस्माभिः अत्र कश्चन पक्षः दृष्टः। भवतु एतेन व्याजेन ग्रन्थकर्तुः अभिप्रायः अपि ज्ञातः, तस्य खण्डनपक्षः नागेशादिभिः यः तत्र उपस्थापितः वर्तते सः अपि अस्माभिः अत्र किञ्चित् स्पृष्टः। विस्तरार्थं तु तत्र शब्देन्दुशेखरग्रन्थः एव द्रष्टव्यः इति व्याख्यात्रा उक्तमेव। भवतु प्रकृते मूलपङ्क्तिगतविचारस्तु अस्माकं स्पष्टः एव इति एतावान् विचारः अस्माभिः अस्माकं क्रमे गतपाठे अष्टमे पाठे कृतः। समीचीनं। तदधुना नवमः पाठः अपत्याधिकारप्रकरणस्य भवति आरब्धः। तदेव नाम समर्थानां प्रथमाद्वा इत्यत्र समर्थः पदविधिः इति एषा व्यवस्थापि अनुवर्तते खलु। यद्यपि अस्माभिः तत्र समर्थानां प्रथमाद्वा इति सूत्रपठनसमये एव तत्र उभयविधसामर्थ्यस्य प्रयोजनं सामान्येन दृष्टम् आसीत्, परन्तु ग्रन्थकारः इदानीं मूले तस्य चर्चां कुर्वन् अस्ति। अतः गतपाठे तत्र गतपाठस्य अन्तिमा पङ्क्तिः व्याख्यायाः इत्थम् आसीत्, विस्तरस्तु शब्देन्दुशेखरे ज्ञेयः इति। ततः अग्रे अधुना अस्माभिः पठनीयं वर्तते। तत्र कथयति वस्त्रम् उपगोरपत्यं चैत्रस्य इति। नाम तदर्थं तत्र मूले कः विषयः आरब्धः सः द्रष्टव्यः। किमुक्तं तत्र समर्थपरिभाषया नेह इति। समर्थपरिभाषा नाम का? समर्थः पदविधिः इति या परिभाषा, तया परिभाषया अत्र किन्न अत्र नाम उपगुशब्दात् अपत्यार्थकः प्रत्ययः न। क्व न इति चेत् तत्र उदाहरणं दत्तं। तत्र समर्थः पदविधिः इत्यपि सूत्रम् अस्माभिः समासप्रकरणस्य आरम्भे पठितमेव, अतः वयं जानीमः तत्र सामर्थ्यं कीदृशं विवक्षितं भवति, सामर्थ्यस्य प्रकाराश्च कति वर्तन्ते इति सर्वम् अस्माभिः दृष्टम् अस्ति। अस्तु, व्याख्यायां प्रविशामः। किं कथयति? कथयति अत्र उपगुशब्दात् अपत्ये अणं न भवति। क्व अस्मिन् वाक्यं किमस्ति? वस्त्रम् उपगोः अपत्यं चैत्रस्य इति अस्ति वाक्यम्, एवं खलु? तर्हि अत्र उपगुशब्दात् अपत्यार्थकः अणप्रत्ययः न भवति। कुतः न भवति? तत्र कथयति उपगोः वस्त्रेण एव अन्वयात् इति। उपगुशब्दस्य अन्वयः कुत्र वर्तते इति चेत् वस्त्रे वर्तते, अथवा वस्त्रेण सह तस्य अन्वयः नाम सम्बन्धः वर्तते इत्यर्थः।
एवं किल। अतः अपत्येन सह तस्य सम्बन्धः नास्ति इति कारणात् तत्र सामर्थ्यं नास्ति। नाम अत्र पदविधिः वर्तते, पदसम्बन्धी एषः विधिः वर्तते। कः विधिः? तद्धितविधिः, एवं खलु। अतः तद्धितविधिरपि यदि कर्तव्यः, तद्धितप्रत्ययविधानमपि यदि कर्तव्यं, तर्हि तत्रापि पदेषु मिथः सामर्थ्यम् अपेक्षितं वर्तते। सामर्थ्याभावात् यः कोऽपि पदविधिः न सम्पद्यते इति। एतादृशाः एव विचाराः अस्माभिः कतिपये समर्थः पदविधिः इति सूत्रपठनसमये अपि कृताः आसन्। अस्तु, एवं तर्हि किमग्रे उच्यते? उपगोः तत्र वस्त्रेण एव अन्वयः नाम सम्बन्धः वर्तते, न तु अपत्येन। अग्रे कथयति, यद्यपि तत्सम्बन्ध्यपत्ये, एवं खलु, प्रत्ययविधानात् इह च अपत्यस्य तच्छब्दवाच्य उपगुसम्बन्धाभावादेव अत्र प्रत्ययस्य न प्रसक्तिः। नाम यद्यपि तत्सम्बन्ध्यपत्ये इति खलु उक्तं, नाम क्व तस्यापत्यम् इत्यत्र तस्य नाम तच्छब्देन सम्बद्धं भवति यत् अपत्यं, तादृश अर्थे एव तत्र प्रत्ययविधानम् उच्यते। केन? तस्यापत्यम् इत्यनेन। इह च, इह नाम क्व? वस्त्रम् उपगोः अपत्यं चैत्रस्य। कथयति, अपत्यस्य तच्छब्दवाच्य उपगुसम्बन्ध अभावात्, नाम अपत्यं यद्वर्तते तस्य अपत्यस्य तच्छब्दवाच्य, तच्छब्देन वाच्यः वर्तते कः? उपगु इति शब्दः। तद् उपगुसम्बन्धस्य अभावः वर्तते। केन सह? अपत्यम् इत्यनेन सह। नाम अपत्यम् इत्यनेन सह अत्र उपगु इति न सम्बध्यते। कुतः? तस्य अन्यत्र अन्वयः वर्तते। अतः एतादृशसम्बन्धाभावादेव अत्र प्रत्ययस्य प्रसक्तिः न भवति, एवं खलु। नाम उपगु इत्यस्मात् अपत्यार्थकस्य प्रत्ययस्य प्रसक्तिः न भवति, एवं वा न वा? कुतः? तेन सह नाम सम्बन्धः नास्ति तस्य। अतः कथयति अग्रे, तथापि ऋद्धस्य औपगवम् इत्यादिवारणाय सामर्थ्यम् एकार्थिभावलक्षणम् आश्रयणीयम् इति भावः। नाम एकार्थिभावलक्षणं सामर्थ्यम् अत्र आश्रयणीयमेव, एवं खलु। क्व? नाम तद्धितविधावपि इत्यर्थः। अन्यथा तत्र किं पश्यन्तु, तथापि ऋद्धस्य औपगवम् इति, नाम तत्र कश्चन उपगुः वर्तते, एवं खलु। अथवा तदेव, नाम कश्चन ऋद्धः वर्तते, सः कः? उपगुः इति। तर्हि तस्य ऋद्धस्य उपगोः अपत्यम् औपगवम् इति वक्तुं न शक्नुमः, एवं खलु। ऋद्ध नाम उपगुः इत्यस्य विशेषणं किं? ऋद्धः इति। उपगुः ऋद्धः वर्तते, समीचीनम्। उपगुः कीदृशः वर्तते? उपगुः ऋद्धः वर्तते। ऋद्धः नाम समर्थः अथवा सम्पन्नः इति, आढ्यः वा। तर्हि तादृशस्य ऋद्धस्य उपगोः अपत्यं यदि वक्तव्यं, तर्हि तत्र कञ्चन एकमेव अर्थमादाय तत्र अस्माभिः प्रत्ययः कर्तुं शक्यते, एवं खलु। सः उपगुः अस्ति यः, सः ऋद्धोऽपि वर्तते, नाम ऋद्धार्थस्यापि तस्मिन् अस्माभिः समावेशः कर्तव्यः। उपगुः यः वर्तते उपगोः उपग्वर्थस्यापि तस्मिन् समावेशः कर्तव्यः इति चेत् अर्थद्वये सति तत्र अस्माभिः प्रत्ययः कर्तुं न शक्यते। एकार्थिभावः एव आश्रयणीयः इत्यर्थः, समीचीनं। नाम यः उपगुः ऋद्धोऽपि वर्तते, अतः तादृशस्य
ऋद्धस्य उपगोः अपत्यं ऋद्धस्य औपगमम् इति वक्तुं न शक्नुमः। अनिष्टः प्रयोगः सः। ऋद्धस्य उपगोः अपत्यम् इत्येव वक्तव्यं। कुतः? यतः तत्र अर्थद्वयस्य उपस्थितिः वर्तते। उपगोः कीदृशः वर्तते? ऋद्धः वर्तते। तादृशस्य ऋद्धस्य उपगोः अपत्यम् इति वक्तुं वयं ऋद्धस्य औपगमम् इति वक्तुं न शक्नुमः। तर्हि अर्थभेदः एव भविष्यति। यः अर्थः अस्माकं कृते अपेक्षितः सः अर्थः न लप्स्यते। अर्थः कः अपेक्षितः? ऋद्धः यः वर्तते उपगुः तस्य अपत्यम्। परन्तु आम्, यदि ऋद्धस्य इत्यस्य अर्थस्य अत्र समावेशः नास्ति, केवलः उपगुः एव विवक्षितः, तर्हि तादृशस्य उपगोः अपत्यम् औपगवं भवति इति। आम्, यदि ऋद्धस्य इत्यपि विशेषणम् उपगु इत्यस्य कृते दातव्यं तर्हि तत्र वाक्यत्वेन एव व्यवहारः भविष्यति। ऋद्धस्य उपगोः अपत्यम् इत्येव वक्तव्यं। ऋद्धस्य औपगवम् इति न वक्तुं शक्यते। तर्हि तु ऋद्धः कश्चन अन्यः भविष्यति। यद्यपि वाक्यस्य अस्य सङ्गतिः स्यात्, परन्तु सन्दर्भान्तरे सङ्गतिः स्यात्। नाम ऋद्धः कश्चन वर्तते, तस्य ऋद्धस्य अयम् अस्ति कः? औपगवः। अथवा इदम् अस्ति किम्? औपगवम् इति। अपत्यादि किमपि। अथ एतादृशस्थानेषु अपि किम् उक्तवान्? इत्यादिवारणाय, नाम एतादृशस्थानेषु अपि तत्र अणप्रत्ययः न स्यात्। अतः कथयति सामर्थ्यं नाम औपगममित्यादिवारणाय सामर्थ्यम् एकार्थीभावलक्षणम् आश्रयणीयं। नाम तत्र एकार्थीभावलक्षणाख्यसामर्थ्यम् एकार्थीभावाख्यं सामर्थ्यमेव अत्र आश्रयणीयम् इति। एतदर्थं तत्र समर्थः पदविधिः इत्यतः सामर्थ्यस्य अत्र समावेशः कर्तव्यः। अन्यथा तत्र नाम वस्त्रम् उपगोः अपत्यं चैत्रस्य इत्यत्र तु प्रकारान्तरेणापि निवृत्तिः भवत्येव। नाम उपगुशब्दात् अपत्यार्थकस्य अणशब्दस्य निवृत्तिः प्रकारान्तरेणापि भवत्येव। तच्च प्रकारान्तरं गतपङ्क्तौ उक्तमेव। परन्तु वस्तुतः समर्थः पदविधिः इत्यतः सामर्थ्यस्य अत्र अनुवृत्तेः अथवा अधिकारस्य वा प्रयोजनम् एतदर्थं वर्तते। नाम एकार्थिभावलक्षणं सामर्थ्यम् एव अत्र अस्माभिः प्रत्ययविधानाय आश्रयणीयं। क्व तद्धितविधावपि इति व्याख्यात्रा तत्र उक्तं। यद्यपि अयं विषयः अतिरिक्तः मूलेनोक्तः, समीचीनम्। अयं विषयः व्याख्यात्रा उच्यमानः वर्तते। अतः तस्य विषयस्य तद् भाष्यादीनां ग्रन्थानां स्वारस्यं पुरस्कृत्य वा अथवा शेखरादीनां प्रौढग्रन्थानां स्वारस्यं पुरस्कृत्य व्याख्यात्रा इदमुक्तम् अस्ति। यद्यपि मूले तु स्पष्टः एव अस्ति विषयः। नाम समर्थपरिभाषया, नाम समर्थः पदविधिः इति परिभाषया वस्त्रम् उपगोः अपत्यं चैत्रस्य इत्यत्र उपगु इत्यस्य वस्त्रे अन्वयः, अपत्यम् इत्यस्य चैत्रे अन्वयकारणात् तत्र उपगुशब्दात् अपत्यार्थकः प्रत्ययो न भवति इति। मूलस्य तु अभिप्रायः एतावान् एव। समीचीनम्। तत्र मूले समर्थानां प्रथमाद्वा इति सूत्रे प्रथमात् इति कुतः उक्तं तद्विषये इदानीं चर्चां कुर्वन् अस्ति। पृच्छति मूले किं प्रथमात् किं नाम समर्थानां प्रथमाद्वा इत्यत्र प्रथमात् इति कुतः पठ्यते, किमर्थं पठ्यते तदुच्यते। तत्र कथयति व्याख्याता अपत्यवाचकादिति। तत्र मूले उक्तं किम्? अपत्यवाचकात् षष्ठ्यर्थे मा भूत् इति। एवं खलु प्रथमात् समर्थानां प्रथमाद्वा इत्यत्र प्रथमात् इति ग्रहणस्य प्रयोजनं नाम अपत्यवाचकात् षष्ठ्यर्थे मा भूत्। अपत्यवाचकः यः शब्दः वर्तते तस्मात् षष्ठ्यर्थे मा भूत्। समर्थानां वा इत्येव यदि उच्येत तर्हि तु अपत्यवाचकादपि भविष्यति षष्ठ्यर्थे। एतावता अस्माभिः अपत्यवाचकात् प्रत्ययः न क्रियते।
उपगोः अपत्यं तत्र उपगु इत्यस्मात् शब्दात् खलु अणकृतः औपगवः इति प्रयोगः साधितः एवं खलु। तर्हि तत्र उपगुः यः अस्ति सः जनकवाचकः वा अथवा अपत्यवाचकः वा इति चेत् जनकवाचकः। उपगुः तत्र पिता वर्तते, तस्य अपत्यम् इत्यस्मिन् अर्थे प्रत्ययः क्रियते। यदि तु प्रथमात् इति निवेशः तत्र समर्थानां प्रथमाद् वा इत्यत्र न क्रियेत, तर्हि अपत्यवाचकः यः शब्दः वर्तते तस्मादपि प्रत्ययः स्यात्। तद् इतोपि स्पष्टं भविष्यति यदा वयं व्याख्यानं पश्यामः। पश्यन्तु किं कथयति। उपगुः अपत्यम् अस्य, एवं खलु। तत्र विग्रहे अन्तरं पश्यन्तु। उपगुः अपत्यम् अस्य, पूर्वम् अस्माभिः कथं विग्रहः क्रियते स्म? उपगोः अपत्यं, समीचीनम्। उपगोः अपत्यम् इति भिन्नः विषयः, उपगुः अपत्यम् अस्य इति भिन्नः विषयः। उपगोः अपत्यम् इत्यत्र उपगुः पिता भवति अथवा तदेव जनकः भवति, जनकस्थाने तिष्ठति। उपगुः अपत्यम् इत्यत्र तु उपगुः इति स्वयम् अपत्यस्थाने स्थितः वर्तते इति भेदः अवगन्तव्यः विग्रहे, समीचीनम्। अतः किं कथयति? उपगुः अपत्यम् अस्य देवदत्तस्य, तर्हि तत्र पिता कश्चन अन्यः वर्तते, कः? देवदत्तादिः, समीचीनम्। उपगुः अपत्यम् अस्य देवदत्तस्य इत्यर्थे औपगवः देवदत्तः, नाम एषः देवदत्तः औपगवः वर्तते। कुतः? यतः अस्य अपत्यम् उपगुः वर्तते इति मा भूत् इत्येतदर्थः। नाम एतादृशः अर्थः, एतादृश अर्थे अपि उदाहरणानि यथा न स्युः तदर्थं तत्र प्रथमात् इति पठितम्, एवं खलु। एतदर्थं तत्र प्रथमात् इति पदनिवेशः कृतः, सः पदनिवेशः एतदर्थः वर्तते इति, समीचीनं। तर्हि प्रथमान्तः यः नास्ति तत्र निर्दिष्टः यः भवति तस्मात् प्रत्ययः न, परन्तु अन्यनिर्दिष्टात् अपि प्रत्ययः भविष्यति। यथा उपगुः अपत्यम् अस्य देवदत्तस्य, सः औपगवः देवदत्तः, समीचीनं। तर्हि तस्य अपत्यम् इत्यत्र अपत्यमिति प्रथमान्तं वर्तते खलु। अतः तस्मात् अपत्यवाचकात् शब्दात् अपि प्रत्ययः यथा न स्यात्। अपत्यवाचकः शब्दः उपगु इति वर्तते, नाम उपगोः विवक्षायाम्, उपगोः अपत्यत्वविवक्षायां प्रत्ययवाचकः शब्दः उपगुः इत्येव वर्तते। अतः तस्मात् तर्हि प्रत्ययः स्यात्। तर्हि उपगुः अपत्यम् अस्य देवदत्तस्य, अतः एषः देवदत्तः औपगवः देवदत्तः अस्ति इति अर्थः अपेक्षितः, इति अर्थः स्यात् कदाचित्। अयं तु अर्थः अनिष्टः, अथवा अर्थे अयं प्रयोगः न युज्यते, अनिष्टः प्रयोगः। उपगोः अपत्यम् इत्यस्मिन् एव अर्थे प्रयोगः इष्टः इति कृत्वा तत्र समर्थानां प्रथमाद्वा इत्यत्र प्रथमात् इत्युच्यते। अतः तत्र सूत्रेषु तत्र प्रथमतया यत् पदं पठ्यते तेन निर्दिश्यते यः शब्दः, यस्य शब्दस्य निर्देशः भवति तद्वाचकात् एव प्रत्ययः भवति इत्युच्यते, समीचीनम्। अग्रे कथयति। तदुक्तमेव खलु। न, अग्रे इतोपि विस्तरेण कथयन् अस्ति। प्रथमात् इत्युक्तौ तु तस्यापत्यमिति सूत्रे षष्ठ्यन्तस्य एव प्रथमोच्चारितत्वात्, षष्ठ्यन्तत्वेन तत्र षष्ठ्यन्तस्य तस्य इति पदमेव तत्र प्रथमतया उच्चारितं वर्तते। उपगु इति प्रथमान्तात् न भवति इत्यर्थः, नाम उपगु इति प्रथमान्तात् प्रत्ययः न भवति, परन्तु उपगु इति षष्ठ्यन्तात् एव प्रत्ययः भविष्यति, समीचीनं। मूले किमुक्तम्? अपत्यवाचकात् षष्ठ्यर्थे मा भूत्, नाम अपत्यमिति यत् प्रथमान्तं वर्तते तत्र सूत्रे, अपत्यं तस्य अस्मिन् अर्थे प्रत्ययः न भवतु, तस्य अपत्यम् इत्यस्मिन् एव अर्थे प्रत्ययः भवतु,
अपत्यं तस्य नाम उपगुः अपत्यं देवदत्तस्य एतादृशप्रथमान्तात् षष्ठ्यर्थे प्रत्ययः न भवतु परन्तु षष्ठ्यन्तात् प्रथमार्थे प्रत्ययः भवतु तदर्थम् अत्र प्रथमात् इत्युक्तम् अतीव तत्र जागरूकतया एषः विचारः अवगन्तव्यः यतः अत्र एषा स्पष्टता यदि अस्ति तर्हि अग्रिमेषु विचारेषु अस्माकं निर्भ्रान्ततया शास्त्रे अग्रिमेषु विचारेषु च प्रवेशः भवति गमनं भवति अस्तु समीचीनम् अतः तत्र प्रथमात् इति वक्तव्यमेव समर्थानां प्रथमाद्वा इति अधुना अग्रे कथयति वाग्रहणाद्वाक्यमपि इति नाम वाग्रहणात् पक्षे वाक्यमपि भवति भोः इति तत्र समर्थानां प्रथमाद्वा इति कथयति व्याख्यातारं पश्यन्तु वाग्रहणाभावे हि तद्धितस्य नित्यत्वात् उपगोः अपत्यम् इति वाक्यं न स्यादिति भावः परन्तु वाक्यं तु तदपि अपेक्षितम् अथवा तदपि व्यवह्रियते एव किम् उपगोः अपत्यम् इत्यपि खलु वाक्यं व्यवह्रियते एव खलु अतः उपगोः अपत्यम् इति वाक्यमेव न स्यात् वा न वा यदि वाग्रहणं समर्थानां प्रथमाद्वा इत्यतः वा इत्यपि अधिकारः यदि न क्रियेत तर्हि तु तद्धितयुक्तानि प्रयोगानि तद्धितयुक्ताः एव प्रयोगाः श्रूयेरन् परन्तु तथा नास्ति वाङ्मये तु विग्रहरूपेण नाम तद्धितार्थे विद्यमानानां पदानां विग्रहरूपेण अपि व्यवहारः दृश्यते एव खलु उपगोः अपत्यम् इत्यपि खलु वदामः औपगवः इत्येव प्रयोगः सर्वथा भवति इति नास्ति सोऽपि भवति परन्तु पक्षे वाक्यमपि भवति खलु अतः तद्वाक्यं न स्यात् यदि वाग्रहणं समर्थानां प्रथमाद्वा इत्यत्र न स्यात् तर्हि समीचीनम् इति तत्र समर्थानां प्रथमाद्वा इत्यत्र विद्यमानानां तत्र पदानां प्रयोजनम् अत्र उक्तम् अग्रे किं कथयन्नस्ति तत् पश्यामः ननु उपग्वपत्यम् इति कथनषष्ठीसमासः समासोऽपि व्यवह्रियते उपगोः अपत्यम् इति वाक्यं तु अस्ति सत्यम् अपि च तद्धितप्रयोगोऽपि वर्तते औपगवः परन्तु उपग्वपत्यम् इति समासोऽपि उच्यते खलु अत्र समस्तप्रयोगः अपि दृश्यते एवं रीत्या तर्हि कथमत्र षष्ठीसमासः कुतः इति चेत् तद्धितानां समासापवादत्वात् तद्धिताः ये भवन्ति ते समासापवादभूताः भवन्ति एवं किल न समासस्य तत्र अपवादः भवति कः तद्धितः अथवा तद्धितव्यवस्था समासस्य अपवादव्यवस्था भवति एवं खलु उपगोः अपत्यम् इत्यत्र षष्ठीसमासे प्राप्ते तद्धितव्यवस्थया षष्ठीसमासस्य बाधः क्रियते तत्र षष्ठीसमासः प्राप्तः भवति परन्तु एतेन तु उच्यते अत्र समासः न अत्र तु उपगोः अपत्यम् एतस्मिन् अर्थे अणप्रत्ययः भवतु औपगवः इति रूपं सिद्धं भवतु इत्युच्यते परन्तु तद्धितानां समासस्य अपवादत्वं यदि अस्माभिः स्वीक्रियते तर्हि अपेक्षितानि अभीष्टरूपाणि उपग्वपत्यम् इति समासरूपाणि यानि वर्तन्ते तानि तर्हि कथं श्रूयन्ते तु तानि अपि क्व वाङ्मये तर्हि तेषाम् अन्वाख्यानं कथं स्यात् तत्र का युक्तिः तर्हि दर्शनीया इति एका समस्या अग्रे किं कथयति न च तद्धितानां पाक्षिकत्वात् तदभावपक्षे षष्ठीसमासो निर्बाधः इति वाच्यं नाम तद्धितानां पाक्षिकत्वं भवति नाम एकस्मिन् पक्षे प्रवर्तन्ते अपरस्मिन् पक्षे न प्रवर्तन्ते
पाक्षिकत्वात् तदभावपक्षे नाम यस्मिन् पक्षे तद्धिताः न भवन्ति तस्मिन् पक्षे षष्ठीसमासः निर्बाधः नाम षष्ठीसमासः निर्बाधः नाम षष्ठीसमासाय या कापि बाधः नास्ति इति वाच्यं नाम एवमपि न वक्तव्यं। कुतः कथयति अपवादेन मुक्ते उत्सर्गः न प्रवर्तते इति। नाम अपवादात् मुक्तः यदा उत्सर्गः सः उत्सर्गः न प्रवर्तते इति। अत्र अपवादः कः? तद्धितः। उत्सर्गः कः? समासः। तदेव उक्तं खलु नाम तद्धितानां पाक्षिकत्वात् नाम तद्धितप्रत्ययः तत्र विकल्पेन भवति खलु। उक्तमेव खलु उपरि वाग्रहणाद् वाक्यमपि इत्युक्तमेव खलु। अतः एकस्मिन् पक्षे एव तत्र तद्धितविधिः भवति, अपरस्मिन् पक्षे तु वाक्यं भवति। वाक्यं यत्र वर्तते तत्र समासः भवितुमेव अर्हति खलु। कः क्लेशः पक्षे? तर्हि तत्र नियमः अस्ति कः? अपवादेन मुक्तः उत्सर्गः न प्रवर्तते। अपवादात् यदि मुक्तः अभूत् एषः कः? उत्सर्गः। उत्सर्गः नाम सामान्यशास्त्रं। प्रकृते उत्सर्गः कः? समासः। अपवादः कः? तद्धितः। उत्सर्गः न प्रवर्तते इति विषयः अस्माभिः कुत्र पठितः? तत् स्मारयन्नस्ति अग्रे। उत्सर्गो न प्रवर्तते इति पारे मध्ये षष्ठ्या वा इति वाग्रहणेन ज्ञापितत्वात्। नाम तत्र वाग्रहणेन एषः न्यायः ज्ञाप्यते कः? अपवादेन मुक्ते उत्सर्गो न प्रवर्तते इति। तस्य च प्रयोजनानि अस्माभिः पारे मध्ये षष्ठ्या वा इति समासप्रकरणे एव स्फुटीकृतानि आसन्। समीचीनम्। अतः प्रकृते कथं तर्हि पक्षे समासः अपि स्यात् इति चेत् सत्यं समासः अपि भवति, परन्तु तत्रापि काचित् युक्तिः अस्माभिः आश्रयणीया। सा युक्तिः का भवति इत्यतः आह किमाह तदर्थं मूले द्रष्टव्यं। मूले किमाह अर्थात् मूले किं कथयति इत्यर्थः। कथयति दैवयज्ञे इति मूले पश्यन्तु किम् उक्तं? दैवयज्ञे शौचिविर्क्षिसात्यमुग्रिकाण्ठे विद्धिभ्योऽन्यतरस्याम् इति एकं सूत्रमस्ति दीर्घं। चतुर्थाध्यायस्य प्रथमपादस्य 81तमं सूत्रं भवति एतत्। किं? दैवयज्ञे इति। समीचीनं। ततः अग्रेव एतत् सर्वमपि समर्थानां प्रथमाद्वा एतद् किं तस्यापत्यम् इत्यादीनि सूत्राणि ततः अग्रे एव आरभ्यन्ते। एवं खलु समर्थानां प्रथमाद्वापि ततः अग्रे एव वर्तते। 81तमं सूत्रं वर्तते दैवयज्ञे शौचिवृक्षिसात्यमुग्रिकाण्ठे विद्धिभ्योऽन्यतरस्याम् इति। तत्र अन्ते किं पदं वर्तते? अन्यतरस्याम् इति। ततः परं तत् एतत् समर्थानां प्रथमाद्वा प्राग्दैव्यतोण् इति इमानि सूत्राणि भवन्ति। तर्हि कथयति तस्यापत्यमपि इतः अनन्तरमेव अस्ति, वयं जानीमः। यतः तत्र तस्यापत्यमिति 92तमं सूत्रं वर्तते। मूले उक्तवान् किमुक्तवान्? दैवयज्ञे इति सूत्रात् अन्यतरस्यां ग्रहणानुवृत्तेः नाम तस्मात् सूत्रात् अन्यतरस्याम् इत्यस्य अनुवर्तनं भवति। कथयति ग्रहणानुवृत्तेः समासोऽपि अर्थात् समासोऽपि भवति इत्यर्थः। समस्तपदं च उदाहरति। किम्? उपग्वपत्यं। यथा राज्ञः पुरुषः राजपुरुषः तद्वत् उपगोः अपत्यम् उपग्वपत्यम् इत्यपि भवति इत्यर्थः। समीचीनम्। व्याख्याता किं कथयति? दैवयज्ञे इति सूत्रादिति स्पष्टं मूले एव स्पष्टः अस्ति विषयः। तत्र विशेषेण शास्त्रार्थः अथवा इतोपि सरलीकृत्य वक्तव्यमिति नास्ति। नाम तस्मात् सूत्र अन्यतरस्याम् इत्यस्य च अर्थं वयं जानीमः। तस्मात् सूत्रात् अन्यतरस्याम् इत्यनुवर्तते। अन्यतरस्याम् इत्यस्य अर्थः विकल्पः नाम विकल्पेन भवति इति। समीचीनम्। अतः पक्षे समासः अपि भवति। एकस्मिन् पक्षे तत्र तद्धितप्रत्ययोऽपि भवति। समीचीनम्। अतः तिस्रः स्थितयः अत्र। वाक्यत्वेन अपि व्यवहारः उपगोः अपत्यं, समासत्वेन अपि व्यवहारः उपग्वपत्यं, पुनः तद्धितत्वेन अपि व्यवहारः। समीचीनम्। औपगवः इति
त्रयाणामपि प्रयोगाणां समान एव अर्थः इत्यर्थः। समीचीनम् इति तत्र पक्षे समासोऽपि भवति इति विषयः स्पष्टीकृतः। उदाहरणं च दत्तम् उपगवपत्यम्। अग्रे किं कथयति व्याख्याता? कथयति जातित्वादिति इति। तत्र मूले उक्तं खलु, किमुक्तं तत् पश्यन्तु। जातित्वात् ङीष्, जातित्वां ङीष्, तत्र परसवर्णं विधाय लिखितवान्। जातित्वां ङीष्, यरोनुनासिको वा, यद्यपि तत्र विच्छिद्य वदामः यदि, तर्हि जातित्वात् ङीष् क्व औपगवी इत्यत्र स्त्रियाम् उदाहरन् अस्ति। कथयति अग्रे, अपत्यार्थक अनन्तस्य औपगवशब्दस्य गोत्रञ्च चरणैः सह इति जातित्वात् ङीष् इत्यर्थः। तत्र सकृदाख्यात निर्ग्राह्य लिङ्गानाञ्चन सर्वभाक् इत्यादि तत्र जातेः लक्षणम् अस्माभिः स्त्रीप्रत्ययप्रकरणे विस्तरेण सूक्ष्मतया पठितं वर्तते। तत्र जातिलक्षणमिदमपि आसीत्, गोत्रञ्च चरणैः सह, तदिदमपि स्मर्तव्यम्। अतः कथयति इति जातित्वात्, नाम उपगुशब्दे गोत्रञ्च चरणैः सह इति लक्षणमादाय उपगुशब्दस्य जातित्वम् अस्ति। अतः जातित्वात् प्रकृते ङीष् भवति इत्यर्थः। अर्थात् तत्र जातेरस्त्रीविषयादयोपधात् इत्यनेन सूत्रेण ङीष् भवति स्त्रीत्वविवक्षायाम्। औपगव ङी, औपगव इ भत्वात् सत्यं वकारोत्तरवर्ति अकारः लुप्यते। औपगव इ, औपगवी सुप्रत्ययः, तस्य लोपः, औपगवी इति रूपं सिद्धं भवति इत्यर्थः। समीचीनम्। ततः प्रकृते कदाचित् भवतां शङ्का स्यात्, अत्र अण्णन्तत्वादपि अणप्रत्यान्तत्वादपि तत्र ङीप् स्यात् खलु। यतः अण अन्ते वर्तते टिड्ढाणय टित् ढ अण अञ् अण्णन्तता वर्तते, अतः प्रकृते ङीप् स्यात् खलु इति चेत् सत्यं स्यात्, परन्तु ङीपमपि प्रबाध्य जातिलक्षण ङीष् अत्र प्रवर्तते। कुतः? यतः सः एव अत्र अपेक्षितः। तत्र षित्वात् स्वरे विशेषो भवति। षित्करणात् स्वरे कः विशेषः तत्तु अस्माभिः स्वरप्रकरणे ज्ञास्यते। पित्करणाच्च स्वरे कः विशेषः तदपि स्वरप्रकरणे ज्ञास्यते। अतः प्रकृते ङीबपवादः ङीष् एव प्रवर्तते इत्यर्थः। समीचीनम्। अग्रे मूले उक्तम् आश्वपतः इति व्याख्याता कथयति। अश्वपतेः अपत्यम् इति विग्रहः। अयं प्रयोगः पूर्वमपि साधितः अश्वपत्यादिभ्यश्च इति सूत्रपठनवेलायां। कथयति पत्युत्तरपदलक्षणं ण्यं बाधित्वा, एवं खलु, केन दित्यपत्युत्तरपदाण्यः, अतः ण्यप्रत्ययः प्राप्तः अत्र, परन्तु एषः ण्यप्रत्ययः नापेक्षितः। समीचीनं। कुतः? यतः अश्वपत्यादिगणे तत्र अश्वपतिशब्दस्य पाठसामर्थ्यात् तत्र अण एव भवति। सापि व्यवस्था अस्माभिः पूर्वं पठिता साधारणतद्धित अपत्यासाधारणप्रत्ययप्रकरणे इयमपि व्यवस्था अस्माभिः पठिता। समीचीनं। कथयति पत्युत्तरपदलक्षणं ण्यं बाधित्वा, नाम दित्यपत्युत्तरपदाण्यः इत्यनेन सूत्रेण यः ण्यप्रत्ययः विधीयते तं ण्यं प्रत्ययं बाधित्वा अश्वपत्यादिभ्यश्च इति अण इति भावः, नाम अण एव भवति। अतः आश्वपतः, अश्वपतेः अपत्यम् आश्वपतः इत्येव भवति इत्यर्थः। आश्वपत्यम् इत्यादि तु न भवति इत्यर्थः।
अग्रे दैत्यः मूले दैत्यः व्याख्याता कथयति दैत्य इति दितेरपत्यम् इति विग्रहः दितिः काचित् तस्याः अपत्यं दैत्यः इति भवति। कथयति अग्रे दित्यदिति अर्थात् दित्यदित्यादित्यपत्युत्तरवदान्यः इति ण्यः अणपवादः अणः अपवादः ण्यप्रत्ययः प्रवर्तते। दिति ण्य दिति आदिवृद्धिः तद्धितेषु जामादेः इत्यनेन दैति दैत् य दैत्य सुसस्य ऋत्विसर्गः सति दैत्यः इति रूपं सिद्ध्यति। अत्रापि तदपि स्मरन्तु दिति ण्य इत्यवस्थायां तत्र अन्त्यवृद्धिः प्राप्ता भवति खलु अचुण्यणिति इत्यनेन एवं किल। परन्तु आदिवृद्धिः अन्त्यवृद्धिं प्रबाध्य प्रवर्तते इति अस्माभिः सिद्धान्तः पठित एव अस्ति। अतः दैत्यः इत्येव रूपं समीचीनम्। अन्यथा अन्त्यवृद्धिः यदि स्यात् तर्हि आदिवृद्धिरपि स्यात् अन्त्यवृद्धिरपि यदि स्यात् तर्हि दैत्यै य एवं खलु दैत्यैय इति अनिष्टः प्रयोगः स्यात् यस्तु नापेक्षितः। अतः ते पठिताः सिद्धान्ताः बुद्धौ स्थापनीयाः। अस्तु अग्रे किमुच्यते औत्स् इति कथयति उत्सः कश्चित् उत्सः वर्तते तस्यापत्यमिति विग्रहः नाम उत्सस्य अपत्यम् इति विग्रहः अत्र भवति। अग्रे कथयति उत्सादिभ्यो ञ् इत्यपि सूत्रम् अस्माभिः पूर्वं पठितम् अपत्यासाधारणप्रत्ययप्रकरणे इति ऐ कथयति कस्य अपवादः अग्रे कथयति इयाद्यपवादः नाम इञ इत्यादयः ये अदन्तेभ्यः विहिताः तेषाम् अयम् अपवादो भवति इत्यर्थः। कः ऐ इति स च पूर्वं पठितदेव। अणापि सिद्ध्यति परन्तु स्वरे विशेषः अस्ति। ञित्स्वरितम् इति कश्चन विशेषः स्वरे अग्रे पठिष्यते। समीचीनम्। अतः पूर्वम् उक्तः अपि तत्र प्रयोगः नाम उत्सादिभ्यो ञ इत्यत्र उक्तः अपि प्रयोगः अत्र प्रसङ्गानुरोधेन पुनः उच्यमानः वर्तते स्पष्टतायै येन सम्यक्तया पौर्वापर्यं बुद्धौ संस्थाप्य तद्धितस्य वास्तविकं स्वरूपं भवन्तः बुद्धौ यथा स्थापयेयुः तदर्थं ग्रन्थकारः एतानि रूपाणि पुनः कथयन् अस्ति। अग्रे कुतः नाम पुनः किमर्थं कथयन् अस्ति नाम पुनः वचनम् इदं सर्वं व्यर्थं न परन्तु पूर्वं तु सामान्येन उक्तम् उत्सादिभ्यो सिद्ध्यति औत्सः इति प्रयोगः। अधुना तु तस्य प्रयोगस्य निर्माणविषये इतोपि भवद्भिः अन्याः विशिष्टाः व्यवस्थाः तत्र श्रुताः। अतः तासां व्यवस्थानां ज्ञानानन्तरम् इदानीं भवताम् एतेषां प्रयोगाणां रूपसिद्ध्यर्थम् इतोपि काचित् स्पष्टता लप्स्यते इत्यर्थः। समीचीनम्। अग्रे व्याख्याता कथयति स्त्रैणः पौंस्न इति मूले उक्तं स्त्रैणः पौंस्नः इति। तत्र कथयति स्त्रियाः अपत्यं पुंसः अपत्यम् इति विग्रहः कस्य स्त्रैणः इत्यस्य अपि च पौंस्नः इत्यस्य। किञ्च अपत्यार्थे एव न एतद् भवति अन्येषु अपि अर्थेषु भवन्ति। प्राग्दीव्यतीयेषु अर्थेषु स्त्रीशब्दात् पुंसशब्दात् च स्नै नै च भवति। वत्यर्थे तु न इति पूर्वं पठितमेव अस्माभिः एवं खलु स्त्रीपुंवच्च इति ज्ञापकात्। अतः तदपि सर्वं बुद्धौ स्थापनीयम् अग्रे प्रयोजनाय भविष्यति। अथवा अग्रे अस्माभिः विस्मृतं चेदपि स्वयमेव सन्दर्भानुरोधेन स्मृतं तद् भविष्यति अथवा व्याख्याता स्वयमेव स्मारयिष्यति। अस्तु अग्रे कथयति स्त्रीपुंसाभ्यां नञ्स्नयं भवनात् इति नञ्स्नयौ अणोपवादः इति। वस्तुतः अणोपवादौ इति वक्तव्यं। कौ नञ्स्नयौ नाम नै इति प्रत्ययः स्नै इति च प्रत्ययः अणः अपवादः प्राग्दीव्यतोण् इत्यनेन यः अण् विधीयते तस्य अणः अपवादः अत्र नै अपि च स्नै भवति। समीचीनं। स्त्री नै आदिवृद्धिः स्त्रै न
अणत्वं स्त्रैणः इति रूपं यथा पूर्वं साधितं अत्रापि एवं पौंस्नः पुंस् स्नै संयोगान्तलोपत्वात् सकारस्य लोपः पौं आदिवृद्धिश्च पौं स्न नाम प्रातिपदिकस्य सकारस्य लोपः इत्यर्थः। प्रत्ययगतसकारस्तु तथैव तिष्ठति। एवं वा न वा? अतः पौंस्नः इति प्रयोगः यथा पूर्वं साधितः तद्वदत्रापि समीचीनम् इति एतावान् विशेषः तत्र यः वर्तते समर्थानां प्रथमाद्वा इत्यत्र यः विशेषः इदानीं वक्तव्यः आसीत् सः अधुना उक्तः। यद्यपि तत्सूत्रं पूर्वम् अस्माभिः पठितम् अस्ति, परन्तु ततः पूर्वम् अन्याः अपि विविधाः व्यवस्थाः ग्रन्थकारेण अस्माकं कृते ज्ञापनीयाः आसन् इति कृत्वा ताः विविधाः व्यवस्थाः आदौ उक्त्वा तदनन्तरं पुनः इदानीं समर्थानां प्रथमाद्वा इत्यत्र विद्यमानानां पदानां विषये तत्र सूक्ष्मतया अत्र उक्तवान्, पुनश्च उदाहरणानि प्रदत्तवान् भवतु। एवञ्च तत्र नाम वस्तुतः इमानि सर्वाणि उदाहरणानि कानि? आश्वपतः, दैत्यः, औत्सः, स्त्रैणः, पौंसनः अपत्यार्थे एव तस्यापत्यम् इत्यस्यैव इमानि उदाहरणानि भवन्ति। परन्तु तत्र तत्र विशेषविधानात् सः विशिष्टः प्रत्ययः भवति। प्रत्ययस्य विशेषविधानं नास्ति तर्हि तस्यापत्यम् इत्यनेन एव अण भवति। एवं खलु? अतः तस्यापत्यमिति अर्थपरकं सूत्रमपि वर्तते, प्रत्ययविधायकमपि अर्थकथनेन सह प्रत्ययविधायकमपि सूत्रं वर्तते। न केवलम् अर्थमेव कथयति, प्रत्ययमपि कथयति। सापि स्पष्टता बुद्धौ स्थापनीया। समीचीनम्। इदानीं पूर्वम् असकृत् अस्माभिः अपत्यार्थकप्रत्ययस्य लुकः प्रसङ्गे तस्य गोत्रापत्यं, तस्य युवापत्यम् इत्यादिशब्दाः श्रुताः। तत्र तत्र मया संक्षेपेणापि तद्धितेषु एव पूर्वम् आगतेषु विचारेषु उक्तं गोत्रं नाम इदं, गोत्रापत्यं नाम इदं, युवापत्यं इदं। तच्च अग्रे तत्र अपत्यं पौत्रप्रभृतिगोत्रम् इत्यत्र गत्वा गोत्रं नाम किम् इति तत्र स्पष्टं भविष्यति इत्युक्तम् आसीत्। एवमेव युवापत्यं नाम किम् इति जीववंशे युवा इत्यत्र स्पष्टं भविष्यति इत्युक्तम्। अतः इदानीं वयं गोत्रसंज्ञां युवसंज्ञां च ज्ञास्यामः सूक्ष्मतया। अपि च अपत्याधिकारे अस्मिन् अग्रिमेषु विचारेषु वयम् इदानीं प्रविष्टाः भवामः। समीचीनम्। अस्तु, सूत्रमस्ति अपत्यं पौत्रप्रभृतिगोत्रम् इति। समीचीनम्। तर्हि इदं सूत्रं तत्र चतुर्थाध्यायस्य प्रथमपादस्य 6200तमं सूत्रं भवति। सूत्रस्य तत्र पदच्छेदः द्रष्टव्यः। अपत्यम् इति प्रथमान्तम् अर्थात् प्रथमाविभक्तेः एकवचनान्तं भवति। पौत्रप्रभृति इति तत्र प्रथमाविभक्तेः एकवचनान्तं भवति नपुंसकलिङ्गे। किं? पौत्रप्रभृति। समीचीनं। ततश्च गोत्रम् इत्यपि प्रथमाविभक्तेः एकवचने नपुंसकलिङ्गे भवति प्रयोगः। एवं खलु? त्रीणि अपि पदानि प्रथमाविभक्तेः एकवचनान्ते किञ्च नपुंसकलिङ्गे एव वर्तन्ते। तत्र पौत्रप्रभृति इत्यत्र विग्रहः कश्चन ज्ञातव्यः। तस्य विग्रहः एवं भवति पौत्रः प्रभृतिः यस्य तत् पौत्रप्रभृति। प्रभृतिशब्दः आरम्भार्थे अपि उपयुज्यते इति तत्र तत्र प्रसङ्गेषु अस्माभिः दृष्टमेव।
समीचीनम्। अतः अयं पदच्छेदः। व्याख्या प्रवेष्टव्या, किम् अनुवर्तते किं नानुवर्तते तत्सर्वं द्रष्टव्यं। व्याख्याता कथयति, अपत्याधिकारात् सिद्धे पुनः अपत्यग्रहणं व्यर्थम् इत्यतः आह। नाम अपत्याधिकारादेव सिद्धे सति पुनः अपत्यग्रहणं यद् क्रियमाणं वर्तते तद् व्यर्थम् अस्ति। कुत्र? सूत्रे। किमर्थं? पौत्रप्रभृतिगोत्रम् इत्येव खलु वक्तव्यं। परन्तु भोः तद्व्यर्थं नास्ति, तस्य प्रयोजनं किमपि वर्तते। अतः प्रयोजनं तु यद्वर्तते तदस्माभिः अधुना द्रष्टव्यं वर्तते इति। नाम पुनः अपत्यग्रहणेन कश्चन विशिष्टः अर्थः अत्र विवक्षितः वर्तते। कः अर्थः? तत् पश्यन्तु मूले। अपत्यत्वेन विवक्षितमिति, अर्थात् मूले पश्यन्तु इति व्याख्याता कथयति। सूत्रार्थं पश्यन्तु। अपत्यत्वेन विवक्षितं पौत्रादि गोत्रसंज्ञं स्यात् इति। पौत्रादयः ये सन्ति, पुत्रः नान्तर्भवति तत्र। पौत्रादयः नाम पौत्रादयः अथवा पौत्रादि यद्वर्तते तद् अपत्यत्वेन, अपत्यं नाम सन्ततिः, अपत्यत्वेन यदा विवक्षितं भवति तदा तत् पौत्रादि गोत्रसंज्ञं भवति इति सूत्रस्य अर्थः। एतत् कथनाय एव, एतद् विवक्षयैव तत्र पुनः अपत्यग्रहणं कृतं। यतः तत्र तस्यापत्यम् इत्यस्मात् सूत्रात् अपत्यम् इत्यस्य अधिकारः अत्रापि अस्ति एव खलु। अतः कुतो न तत्र तेनैव निर्वाहः भवतु, पौत्रप्रभृतिगोत्रम् इत्येव सूत्रं भवतु। कुतः अत्रापि आगत्य अपत्यम् इति उच्यते? यद्यपि तद् 92तमं सूत्रम्, एतद् 62,100तमं सूत्रम् इत्यपि स्मर्तव्यं। तथापि अपत्याधिकारः तत्समये एव मया उक्तः आसीत्। नाम कुतः यावत् क्व यावत् तत्र तस्यापत्यम् इत्यस्य सूत्रम् इत्यस्य अधिकारः अस्ति इति चेत् चतुर्थाध्यायस्य प्रथमपादस्य तत्र 670-100तमं सूत्रं यावत् वर्तते। ततः पूर्वमेव अपत्यं पौत्रप्रभृतिगोत्रम् इति अस्त्येव। नाम पादस्य समाप्तिं यावत् वर्तते इत्यर्थः अपत्याधिकारः। अस्तु, तर्हि अग्रे कथयति व्याख्याता, एवञ्च पौत्रत्वादिना विवक्षितानां पौत्रादीनां न गोत्रसंज्ञा इति भावः। एवं खलु? नाम ये अस्माकं पौत्रादयः वर्तन्ते ते पौत्रत्वेन यदि विवक्ष्यन्ते तदा तेषां गोत्रसंज्ञा न, अपि तु मूले सूत्रार्थं पश्यन्तु। पौत्रादि अपत्यत्वेन यदा विवक्षितं भवति, अपत्यत्वेन विवक्षितं पौत्रादि, नाम पौत्रादि अपि अपत्यत्वेन एव यदा, अपत्यं नाम सन्ततिः इति उक्तमेव खलु, तद्विषये अग्रे चर्चा भविष्यति। नाम पौत्रादि यदा अपत्यत्वेन विवक्षितं भवति तदा तेषां गोत्रसंज्ञा, तदा तत्पौत्रादि गोत्रसंज्ञं भवति इत्यर्थः। पौत्रादयः यदि पौत्रत्वेन एव विवक्षिताः भवन्ति तदा तु तेषां गोत्रसंज्ञा न भवति इति भेदः अत्र बुद्धौ स्थापनीयः। समीचीनम्। अग्रे कथयति, सन्ततिर्गोत्रजननकुलान्यभिजनान्वयौ इति कोशतः गोत्रशब्दस्य सन्ततिवाचकत्वात् पुत्रस्यापि गोत्रत्वे प्राप्ते पौत्रादिग्रहणात् इह शास्त्रे, नाम पौत्रादिग्रहणात् इह शास्त्रे पुत्रस्य न गोत्रत्वम् इति स्पष्टीकुर्वन् अस्ति विषयं। पुत्रस्य तु गोत्रत्वं न भवति। समीचीनम्। एवं किल? यतः गोत्रशब्दः सामान्येन सन्ततिवाचकः वर्तते। कः? गोत्रशब्दः। कुतः? कोशे उक्तं खलु। किम् उक्तं? सन्ततिर्गोत्रजननकुलान्यभिजनान्वयौ।
इति कोशे तर्हि तत्कोशतः गोत्रशब्दस्य सन्ततिवाचकत्वात् गोत्रशब्दस्य सन्ततिवाचकत्वं भवति इति कृत्वा पुत्रस्यापि गोत्रत्वे प्राप्ते नाम पुत्रस्यापि गोत्रत्वं प्राप्तं भवति स्म। यतः सन्ततिः तु पुत्रोऽपि वर्तते एव। पौत्रादिग्रहणात् इह शास्त्रे नाम अस्मिन् शास्त्रे तत्र पौत्रादिग्रहणं कृतं खलु पौत्रप्रभृति एवं खलु पौत्रः प्रभृतिः येषाम् अथवा आदिः येषां ते पौत्रप्रभृतयः अथवा यस्य कस्य तद् गोत्रमिति उच्यते खलु तद् गोत्रं पौत्रप्रभृतिः भवति इति अर्थः यः कृतः खलु। अतः पौत्रादिग्रहणात् इह शास्त्रे पुत्रस्य तु न गोत्रत्वं पुत्रस्य गोत्रत्वं न भवति पौत्रादेरेव गोत्रत्वं भवति इति विषयः बुद्धौ सम्यक्तया स्थापनीयः इत्यर्थः। समीचीनम्। अग्रे कथयति ननु तर्हि एतावता स्पष्टं खलु नाम पौत्रादि यद् वर्तते तस्य गोत्रसंज्ञा भवति इति पुत्रस्य तु गोत्रसंज्ञा न भवति परन्तु ते पौत्रादयः यदा अथवा तत् पौत्रादि यदा अपत्यत्वेन विवक्षितं भवति न तु पौत्रत्वेन विवक्षितं भवति इत्यपि बुद्धौ स्थापनीयम्। अग्रे कथयति ननु आत्मजस्तनयः सूनुः सुतः पुत्रः स्वामी त्वमी आहुर्दुहितरन् सर्वे अपत्यन्तोकन्तयोः समे। समीचीनम्। अनुष्टुभिः एव अस्ति चिन्तयामि। पुनः पठामि श्लोकं कोशश्लोकः एषः। आत्मजस्तनयः सूनुः सुतः पुत्रः स्त्रियां त्वमी आहुर्दुहितरन् सर्वे अपत्यन्तोकन्तयोः समे इति। अतः तत्र कोशे एवं रीत्या उच्यते। तत्र कथयति अग्रे व्याख्याता इत्यादि कोशात् नाम कोशे एवं रीत्या पङ्क्तयः दृश्यन्ते। अपत्यशब्दस्य पुत्रः एव रूढत्वात् अपत्यशब्दस्य पुत्रे एव रूढत्वात् नाम पुत्रे एव पुत्रार्थे एव अपत्यशब्दः रूढः भवति इत्यर्थः। अतः पुत्रे एव रूढत्वात् कथम् अपत्यं पौत्रप्रभृतिगोत्रम् इति सामानाधिकरण्यम् एवं खलु। नाम कोशे तु तत्र अपत्यशब्दः पुत्रस्य कृते एव उच्यते। तर्हि पौत्रप्रभृति यद्वर्तते तद् अपत्यं कथं भवितुम् अर्हति अपत्यत्वेन तस्य विवक्षा कथं कर्तुं शक्यते इति खलु। नाम अपत्यं पौत्रप्रभृति इत्यत्र सामानाधिकरण्यं कथं वर्तते नाम अपत्यम् एव पौत्रप्रभृति यत् तत् अपत्यम् इति कथं सङ्गच्छते एवं खलु। एकार्थवृत्तित्वं सामानाधिकरण्यं भवति खलु समासेषु पठितम् अस्माभिः। अपत्यम् इत्यस्य अर्थः यः सः एव पौत्रशब्दस्य अपि स्यात् पौत्रशब्दस्य अपत्यम् इत्यपि अर्थः स्यात् परन्तु अपत्यशब्दस्तु पुत्रार्थे एव व्यवहृतः दृश्यते कोशे न तु पौत्रार्थे व्यवहृतः दृश्यते। अतः एकार्थवृत्तित्वम् इति यत् सामानाधिकरण्यस्य लक्षणमुच्यते तन्न सङ्गच्छते खलु क्व अपत्यं पौत्रप्रभृति इत्यत्र अपत्यमिति कश्चन भिन्नः अर्थः पौत्रप्रभृति इति कश्चन भिन्नः अर्थः। अपत्यम् अर्थात् पुत्रः पौत्रस्सु पुत्रस्य पुत्रः इति अर्थः। अतः कथमिदं सङ्गच्छते यत् सूत्रे उच्यते अपत्यं पौत्रप्रभृतिगोत्रम् इति। अतः नाम तत्र कथम् अपत्यं पौत्रप्रभृतिसामानाधिकरण्यम् इत्युच्यते इति चेत् नाम तत्र एवं यदि शङ्का क्रियते तथा न शङ्कनीयम् इति चेत् मैवं तत्र कोशगतां भ्रान्तिं वारयति व्याख्याता। तथा नास्ति भोः कथयति मैवं नाम एवं न अपत्यशब्दविषये किञ्चित् इतोपि सम्यक्तया ज्ञातव्यं किञ्चित् कोशमेव दृष्ट्वा तत्र निर्णयो न कर्तव्यः अपत्यविषये इतोपि ज्ञातव्यं। कथयति अग्रे स्पष्टीकरणं करोति अपत्यशब्दो हि नात्मजपर्यायः। अपत्यशब्दः यः वर्तते
सः न आत्मजपर्यायः नाम पुत्रपर्यायः नास्ति, किन्तु पुत्रपौत्रादिसन्ततिपर्यायः इति। नाम पुत्रपौत्रादिसन्ततयः याः वर्तन्ते ताः सर्वाः सन्ततयः अथवा पुत्रपौत्रादयः ते सर्वे अपि अपत्यशब्दवाच्याः वर्तन्ते इत्यर्थः। अपत्यशब्देन पुत्राणां पौत्राणाम् अपि तेषामपि पुत्राणाम् अग्रे अग्रे सर्वेषां ग्रहणं भवति इत्यर्थः। कुतः तत्र प्रामाण्यं यच्छति। न पतन्ति नरके पितरो येन तदपत्यम् इति। नाम अपत्यलक्षणम् एवं कृतम् अस्ति भाष्ये। भाष्यं पठनीयं भवता। कुत्र कथयति अग्रे पङ्क्तिविंशतिसूत्रे भाष्ये व्युत्पादितत्वात्। समीचीनं। सन्ति अत्र अन्येपि विशेषाः। एतमेव विचारं स्वीकृत्य पुनः अग्रिमपाठे उपस्थिताः भविष्यामः। अस्मिन् सूत्रे इतोपि वक्तव्यम् अस्ति। तत्सर्वं वयं स्पष्टीकृत्य अग्रिमं प्रपञ्चं प्रवेक्ष्यामः। अद्य तावत् एतावानेव विशेषः अस्मिन् पाठे उच्यते। मङ्गलं मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। एवञ्च अपत्याधिकारप्रकरणस्य 9मः एषः पाठः तत्र सम्पन्नतां गतः।